रुद्रनमकस्तोत्रम् ध्यानम् आपातालनभस्थलान्तभुवनब्रह्माण्डमाविस्फुरत् ज्योतिस्फाटिकलिङ्गमौलिविलसत् पूर्णेन्दुवान्तामृतैः आस्तोकाप्लुतमेकमीशमनिशं रुद्राणुवाकाञ्चपन् ध्यायेत्ईप्सितसिद्धये ध्रुवपदं विप्रोऽभिषिञ्चेत् शिवम् ब्रह्माण्डं व्याप्तदेगाभसितहिमरुचा भासमाना भुजङ्गैः कण्ठे कालाकपर्धा कलितशशिकलाश्चण्डकोदण्डहस्ताः त्यक्षा रुद्राक्षमाला सुललितवपुषः शाम्भवा मूर्तिभेदाः रुद्रा श्रीरुद्रसूक्तप्रकटितविभवा न प्रयच्छन्तु सौख्यम् इत्युक्त्वा सत्वरं साम्भं स्मृत्वा शङ्करपादुके ध्यात्वा ययौ गणाधीशः शिवसन्निधिमादरात् ततः प्रणम्य बहुधा कृताञ्जलिपुटः प्रभुं शम्भुं स्तोतुं मतिं चक्रे सर्वाभीष्टप्रदायकम् गणेश उवाच नमस्ते देवदेवाय नमस्ते रुद्रमण्यवे नमस्ते चन्द्रचूडायाप्युतोष इषवे नमः नमस्ते पार्वतीकान्त एकरूपाय धन्वने नमस्ते भगवन् शम्भो बाहुभ्याम् उत ते नमः इषु शिवतमायाते तया मृडाय रुद्रमा शिवं धनुर्यत् बभूव तेनापि मृडयाधुना शरव्याया शिवतमा तयापि मृडय प्रभो याते रुद्रशिवा नित्यं सर्वमङ्गलसाधनम् तयाभिचाकशीहि त्वं तनुवा मामुमापते अघोरयापि तनुवा रुद्राद्या पापकाशिनी यातया मृडय स्वामिन् सदा शन्तमया प्रभो गिरिशन्तं मगारुद्र अस्ते यामिषु मस्तमे बिभर्षितां गिरित्राद्य शिवां कुरु शिवापति शिवेन वचसा रुद्र नित्यं वाचावधामसि त्वद्भक्तिपरिपूताङ्गं महिंसि पुरुषं जगत् यच्च सर्वजगत् सर्वमक्षमं सुमना असत् यथा तथा वमां रुद्र तदन्यथापि मे प्रभो रुद्रत्वं प्रथमो दैव्योऽभिषक् पापविनाशकः अधिवक्ताद्यवोचन्मां भावलिङ्गार्चकं मुदा अगीन् सर्वान् यातु धान्यः सर्वा अप्यत्यजम्भयन् असौ ताम्रोरुणो बभ्रुः नीलग्रीवः सुमङ्गलः विलोहितोऽस्त्वयं शम्भो त्वदधिष्ठान एव हि नमो नमस्ते भगवन्नीलग्रीवाय मीडुषे सहस्राक्षाय शुद्धाय सच्चिदानन्दमूर्तये उभयोगाग्नियोर्ध्याय धन्वनस्तां प्रमुच्यता सम्प्राप्य धनुरन्येषां भयाय प्रभविष्यति अस्मद्भयविनाशार्थमधुना भयद प्रभो याश्च ते अस्तयिषवः परता भगवोपवाह अवतत्य धनुश्च त्वं सहस्राक्षसते दुषे सुधे मुखानि शीर्यशल्यानां शिवो नः सुमना भव विद्यं धनुरिदं भूयात् विशल्यो बाणवानपि अनेशन्निशवश्चापि ह्याभुरस्तु निसङ्गतिः अपर्धिनो मगेशस्य यदि नाभुर्निसङ्गतिः इषवोऽपि समर्थाश्चेत् सामर्थ्ये तु भयं भवेत् याते हेतिर्धनुरस्ते मीडुष्टमबभूव या तयास्मान् विश्वतस्तेन पालयत्वम यक्ष्मया अनादतायायुधाय नमस्ते दृष्णवे नमः बाहुभ्यां दण्वने शम्भो नमो भूयो नमो नमः
परितेदन्वनो हेतिः विश्वतोऽस्मान् वृणक्तुणः इषुधिस्तव यातावः अस्मधारे निदेहितम् हिरण्यभागवे तुभ्यं सेनान्येते नमो नमः दिशां च पतये तुभ्यं पशूनां पतये नमः त्विषीमते नमस्तुभ्यं नमः सस्पिञ्जरायते नमः पथीनां पतये बब्लुषाय नमो नमः नमो विव्याधिनेन्नानां पतये प्रभवे नमः नमस्ते अरिकेशाय रुद्रायास्तूपवीतिने पुष्टानां पतये तुभ्यं जगतां पतये नमः संसारगेदिरूपाय रुद्रायाप्याततायिने क्षेत्राणां पतये तुभ्यं सूताय सुकृतात्मने अगन्त्याय नमस्तुभ्यं वनानां पतये नमः रोहितायस्तपतये मन्त्रिणे वाणिजाय च कक्षाणां पतये तुभ्यं नमस्तुभ्यं भुवन्तये तत्त्वारिवस्कृतायास्तु मगादेवाय ते नमः ओषाधीनां च पतये नमस्तुभ्यं मगात्मने उच्चैर्घोषाय धीराय धीरान् क्रन्दयते नमः पत्तीनां पतये तुभ्यं कृत्स्नवीताय ते नमः धावते धवलायापि सत्त्वनां पतये नमः आव्यादिनीनां पतये ककुभाय निषङ्घिने स्थेनानां पतये तुभ्यं दिव्येषु धिमते नमः तस्कराणां च पतये वञ्चते परिवञ्चते स्थायूनां पतये तुभ्यं नमस्तेऽस्तु निचेरवे नमः परिचरायापि मगारुद्राय ते नमः अरण्याणां च पतये मुष्णतां पतये नमः उष्णीशिने नमस्तुभ्यं नमो गिरिचराय ते कुलुञ्जानां च पतये नमस्तुभ्यं भवाय च नमो रुद्राय सर्वाय तुभ्यं पशुपते नमः नम उग्राय भीमाय नमश्चाग्रे वधाय च नमो दूरे वदायापि नमो अन्त्रे नमो नमः हनीयसे नमस्तुभ्यं नीलग्रीवाय ते नमः नमस्ते शितिकण्ठाय नमस्तेऽस्तु कपर्दिने नमस्ते व्युक्तकेशाय सहस्राक्षाय मीढुषे गिरिजाय नमस्तेऽस्तु शिपिविट्टाय ते नमः नमस्ते शम्भवे तुभ्यं मयो भव नमोऽस्तु ते मयस्कर नमस्तुभ्यं शङ्कराय नमो नमः नमः शिवाय सर्वाय नमः शिवतराय च नमस्तीर्थाय गूल्याय नमः पार्याय ते नमः आवार्याय नमस्तेऽस्तु नमः प्रतरणाय च नम उत्तरणायापि अराधार्याय ते नमः आलाद्याय नमस्तेऽस्तु भक्तानां वरदाय च नमः षष्ठ्याय पेन्याय सिकत्याय नमो नमः प्रवाक्याय नमस्तेऽस्तु रस्वायास्तु नमो नमः वामनाय नमस्तेऽस्तु भृगते च नमो नमः वर्षीयसे नमस्तेऽस्तु नमो वृद्धाय ते नमः संवृत्वणे नमस्तुभ्यं अग्र्याय नमो नमः प्रथमाय नमस्तुभ्यं आशवे चाजिराय च शीघ्रियाय नमस्तेऽस्तु शीभ्याय च नमो नमः नम ऊर्ण्याय सर्वायाप्यवस्थान्याय ते नमः स्रोतस्याय नमस्तुभ्यं द्वीप्याय च नमो नमः ज्येष्ठाय च नमस्तुभ्यं कनिष्ठाय नमो नमः पूर्वजाय नमस्तुभ्यं नमोस्तपरजाय च मध्यमाय नमस्तुभ्यं अपकल्पाय ते नमः जगन्याय नमस्तुभ्यं बुद्धिन्याय नमो नमः सोऽभ्याय प्रतिसर्याय याम्याय च नमो नमः क्षेम्याय च नमस्तुभ्यं याम्याय च नमो नमः
उर्वर्याय नमस्तुभ्यं कल्याय च नमो नमः श्लोक्याय च अवसान्याय अवस्मन्याय च ते नमः नमो वन्याय कक्ष्याय मौञ्ज्याय च नमो नमः श्रवाय च नमस्तुभ्यं प्रतिश्रवणमो नमः आशुषेनाय शूराय नमोऽस्त्वाशुरथाय च वरूथिने पर्मिने च भिल्मिने च नमो नमः श्रुताय श्रुतसेनाय नमः कवचिने नमः दुन्दुभ्याय नमस्तुभ्यम् आगण्याय च ते नमः प्रजिताय नमस्तुभ्यं कृष्णवे प्रमृषाय च पाराय पारविन्दाय नमस्तीक्ष्णेशवे नमः सुधन्वने नमस्तुभ्यं स्वायुधाय नमो नमः नमः श्रुत्याय पत्याय नमः काट्याय ते नमः नमो नीप्याय सूद्याय सरस्याय च ते नमः नमो नाद्याय भव्याय वैशन्ताय नमो नमः अवट्याय नमस्तुभ्यं नमः कुप्याय ते नमः अवर्ष्याय च वर्ष्याय मेद्याय च नमो नमः विद्युत्याय नमस्तुभ्यं इन्द्रियाय नमो नमः आतप्याय नमस्तुभ्यं वात्याय च नमो नमः रेश्मियाय नमस्तुभ्यं वास्तव्याय च ते नमः वास्तुपाय नमस्तुभ्यं नमः सोमाय ते नमः नमो रुद्राय ताम्राय अपिरुणाय च ते नमः नम उग्राय भीमाय नमः शङ्गाय ते नमः नमस्तीर्थाय गूल्याय सिकत्याय नमो नमः वाक्याय नमस्तुभ्यं इरिण्याय नमो नमः नमस्ते चन्द्रचूडाय प्रपत्याय नमो नमः किंशिलाय नमस्तेस्तु क्षयणाय च ते नमः कपर्धिने नमस्तेस्तु नमस्तेस्तु पुलस्तये नमो गोट्याय गृह्याय गृगाणां पतये नमः नमस्तल्प्याय गेह्याय गुहावासाय ते नमः नाट्याय गक्वरेष्टाय हृदयाय च ते नमः निवेश्याय नमस्तुभ्यं पांसव्याय च ते नमः रजस्याय नमस्तुभ्यं परत्परतराय च नमस्ते अरिकेशाय सूक्ष्याय च नमो नमः हरित्याय नमस्तुभ्यं हरिवर्णाय ते नमः नम ऊर्म्याय सूर्म्याय पर्ण्याय च नमो नमः नमोपगुरमाणाय पर्णसत्याय ते नमः अभिघ्नदे चाक्निदते नमः प्रक्निदते नमः विश्वरूपाय विश्वाय विश्वाधाराय ते नमः त्र्यम्बकाय च रुद्राय गिरिजापतये नमः वेदवेदान्तवेद्याय वृषारूढाय ते नमः अविज्ञेयस्वरूपाय सुन्दराय नमो नमः उमाकान्त नमस्तेस्तु नमस्ते सर्वसाक्षिणे हिरण्यभागवे तुभ्यं हिरण्याभरणाय च नमो हिरण्यरूपाय रूपातीताय ते नमः हिरण्यपतये तुभ्यम् अम्बिकापतये नमः उमायापतये तुभ्यं नमः पापप्रणाशक मीनुष्टमाय दुर्गाय कृद्रुद्राय प्रचेतसे तव्यसे बिल्वपूज्याय नमः कल्याणरूपिणे अपारकल्याणगुणार्णवाय श्रीनीलकण्ठाय निरञ्जनाय कालान्तकायापि नमो नमस्ते धिक्कालरूपाय नमो नमस्ते वेदान्तवृन्दस्तुतसद्गुणाय गुणप्रवीणाय गुणाश्रयाय श्रीविश्वनाथाय नमो नमस्ते काशीनिवासाय नमो नमस्ते अमेयसौन्दर्यसुधानिधान समृद्धिरूपाय नमो नमस्ते धराधराकार नमो नमस्ते
धारास्वरूपाय नमो नमस्ते निगारशैलात्मज अद्वितार प्रकाशहार प्रविभासि वीर वीरेश्वरापार दयानिदान पाहि प्रभो पाहि नमो नमस्ते व्यासोवाच एवं स्तुत्वा मगादेवं प्रणिपत्य पुनः पुनः कृताञ्जलिपुटस्तस्थौ पार्श्वे डुण्डिविनायकः तमालोक्य सुतं प्राप्तं वेदं वेदाङ्गपारगम् स्नेहाश्रुधारा संवीतं प्रागुडुण्डिं सदाशिवः इति श्रीशिवरहस्ये अराख्ये तृतीयांशे पूर्वार्ते गणेशकृतरुद्राध्यायस्तुतिः नाम 10मोऽध्यायः सम्पूर्णम्।